తీసుకోండి. ఒక 5 చెంబులు ఒక్కొక్క మూర్తి సరిపోతాయి. అలాగా ఐదైదు రావు. नमो वृक्षेभ्यो हरिकेतेभ्यो नमस्काराय नमः शम्भवे शमशोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमः कीर्त्याय च पूज्याय च नमः पार्याय च पाद्याय च नमः प्रदर्शनाय चोत्तरणाय च नमः आधार्याय च नाट्याय च नमः कष्प्याय च हेम्याय च नमः त्रिकप्याय च प्रभात्याय च नमः इन्द्याय च प्रपत्याय च नमः श्रीकुंठिताय च शतनाय च नमः प्रपत्तिने च पुलस्तये च नमो गोत्याय च कल्पाय च केत्याय च नमः गात्याय च ब्रह्मवेत्याय च नमो हृदयाय च निधेयाय च नमः पारम्पराय च रजत्याय च नमः शुद्ध्याय च हृदयाय च नमो लोक्याय च लोक्याय च ऊर्ध्याय च सूर्ध्याय च नमः पद्याय च सत्याय च नमो प्रभुरपादाय च विघ्नते च नमः आकिरते च प्रकिरते च नमो ऋषिकेभ्यो देवानां सुरयेभ्यो नमो ऋषिकेभ्यो नमो विचिन्मयेभ्यो नमः आयुर्हतेभ्यो नमः आमीर्भेभ्यः